अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। अद्य राज्यसभायां भविष्यति वन्दे मातरम् इत्यत्र विशेष चर्चा। गृहमन्त्री अमित शाहः कुर्यात् चर्चारम्भम्। विपक्षि सांसदाः अपि चर्चायां स्युः सम्मिलिताः। लोकसभायामद्य निर्वाचनशुद्धौ चर्चा। अद्य कांग्रेस दलपक्षतः राहुल गान्धिनं समेत्य नैके सदस्याः स्युः चर्चा वक्तव्ये प्रतिभागिनः। विधिमन्त्री अर्जुन राम मेघवालः श्वः सदने एतस्मिन् विषये प्रत्युत्तरं प्रदद्यात्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायाम् अद्य एनडीए इति संसदीयदलस्य महत्त्वपूर्णम् उपवेशनम्। अमित शाहः, राजनाथ सिंहः, जेपी नड्डाः अथ अन्ये अपि संसदीय परिषदान्ये सदस्याः अपि स्युः संवलिताः। तान् संसदान् सम्बोधयेत् प्रधानमन्त्री मोदी। तत्रैव रूस यूक्रेन शान्तिवार्तायां चर्चा तीव्रा। यूक्रेन देशस्य राष्ट्रपतिः ज़ेलेन्स्की इत्यसौ लण्डन इत्यतः फ्रांस, जर्मनी, ब्रिटेन इत्येतेषां नेतॄन् सम्मिलितवान्। क्रीडावार्तायां भारत दक्षिणाफ्रीका दलयोः मध्ये 20-20 श्रृङ्खलायाः प्रथमा स्पर्धा अद्य। शुभमन् हार्दिकः च करिष्यतः प्रत्यागमनं। विजयाभिलाषे स्यात् भारतम्। साम्प्रतं वार्ताः विस्तरेण। संसदः प्रवर्तमानसत्रे वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य ध्वनिः गुञ्जायमाना अस्ति। गतदिने लोकसभायाम् एतस्मिन् विषये जातायाः विशेषचर्चायाः अनन्तरम् अद्य राज्यसभायां वन्दे मातरम् इत्येतस्य सार्धैकशतवर्षपूर्तिविषये चर्चा समाचरिता स्यात्। तावत् राज्यसभायाम् एतस्याः चर्चायाः समारम्भं गृहसहकारितामन्त्री अमित शाहः कुर्यात् इत्यवधेयम्। संसदः प्रवर्तमानसत्रे अद्य लोकसभायां निर्वाचनपरिष्कारविषये चर्चा समाचरिता स्यात्। अत्रान्तरे कांग्रेस दलपक्षतः राहुल गान्धिः अथ अनेके अन्ये अपि सदस्याः चर्चायां सहभागितां समाचरेयुः। विधिमन्त्री अर्जुन राम मेघवालः श्वः सदने उक्तप्रकरणे प्रत्युत्तरं प्रकाशयिष्यति। संसदः शीतकालीनसत्रमध्ये अद्य राष्ट्रिय जनतान्त्रिक संयुत्याः संसदीय दलोपवेशनं समाचरितं स्यात्। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् उपवेशने सांसदान् सम्बोधयेत्। एतद् उपवेशनं संसद्भवने समारभेत। भारतीय जनता पार्टी इत्येतेन दलेन निजसांसदाः ससमयम् उपस्थातुं निर्दिष्टाः सन्ति। तत्रैव सोमवासरे अर्थात् गतदिने लोकसभायां वन्दे मातरम् इत्येतस्य ऐतिहासिकमहत्त्वसन्दर्भे गम्भीरा चर्चा सम्पन्ना। इयं चर्चा प्रायः 45 होरात्मिकी अभवत्। एतस्मिन् काले पक्षविपक्षस्य आहत्य 66 सांसदाः स्वविचारान् प्रकाशितवन्तः। चर्चावसरे स्वतन्त्रतासङ्ग्रामे एतस्य गीतस्य भूमिकायां सांस्कृतिकराष्ट्रवादे च आलोचनापराणि वक्तव्यानि अभवन्। चिरं रात्रौ कार्यजातस्य समाप्तेः पश्चात् लोकसभा अद्य पूर्वाह्णस्य 11 वादनं यावत् स्थगिता। तत्रैव लोकसभायां गतदिने राष्ट्रियगीतस्य वन्दे मातरम् इत्येतस्य सार्धैकशतवर्षपूर्त्यवसरमभिलक्ष्य चर्चा समारब्धा। चर्चायाः समारम्भं कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी वन्दे मातरम् इत्यस्य सार्धैकवर्षीयायाः गौरवपूर्णयात्रायाः उल्लेखं कृतवान्। असौ उक्तवान् यत् इयं यात्रा सरला न स्थिता। आपातकालशृङ्खलाभिः सङ्घर्षं कुर्वता राष्ट्रगीतेन एतेन राष्ट्रचेतनायै नवोर्जा दत्ता। अथ अद्यापि एतद् गीतं देशवासिभ्यः सङ्घटनपरां प्रेरणां ददाति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी वन्दे मातरम् इत्येतस्य यात्राविषयके चर्चाकाले उक्तवान् यत् 18 शताब्दे 57तमस्य सङ्ग्रामस्य पश्चात् आङ्ग्लीयानां वर्धमानस्य अत्याचारस्य दमनस्य च मध्ये जनमनस्सु राष्ट्रभावनाम् उत्पादयितुं राष्ट्रगीतस्य एतस्य प्रतिगृहं प्रापणपरं सङ्घर्षं बङ्किम् दा इत्यसौ स्वीकृतवान्।
प्रधानमन्त्री उक्तवान् यत् स्वतन्त्रता संग्रामकाले इमे वीराः वन्दे मातरम् उच्चारयन्तः कण्ठे पाशाः भूत्वा दण्डं कण्ठगतं कृतवन्तः। अथापि इमे सर्वे विभिन्न कारागारेषु आसन्, तथापि तेषां मन्त्रः आसीत् एकं भारतं श्रेष्ठं भारतम् इति। बिना किसी डर के फांसी के तख्त पर चढ़ते थे और आखिरी सांस तक वंदे मातरम, वंदे मातरम, वंदे मातरम, यही उनका भाव घोष रहता था। खुदीराम बोस, मदनलाल ढींगरा, राम प्रसाद बिस्मल, अशफाक उल्लाह खान, रोशन सिंह, राजेंद्र नाथ लाहिड़ी, रामकृष्ण बिस्वास, अनगिनत जिन्होंने वंदे मातरम कहते कहते फांसी के फंदे को अपने गले पर लगाया था। लेकिन देखिए, ये अलग अलग जेलों में होता था, अलग अलग इलाकों में होता था। प्रक्रिया करने वाले चेहरे अलग थे, लोग अलग थे। जिन पर जुल्म हो रहा था उनकी भाषा भी अलग थी, लेकिन एक भारत श्रेष्ठ भारत, इन सब का मंत्र एक ही था, वंदे मातरम। तत्रैव लोकसभायाः अध्यक्षः ओम बिर्लाः उक्तवान् यत् वयं वन्दे मातरम् इत्येतस्य सार्धैकशतवर्षीय गौरवयात्रां स्मरामः। अयम् एकः ईदृशः अमरध्वनिः यस्य प्रत्येकमपि पङ्क्तौ भारतस्य प्रकृतेः, मातृत्वस्य, सौन्दर्यस्य अथ शक्तेः अद्भुतं समन्वयनं वर्तते। एतेन गीतेन लक्षशः भारतीयेषु स्वतन्त्रतायाः स्वप्नस्य साहसः उद्भावितः। सदन में हमारे राष्ट्रीय गीत वंदे मातरम की 150 वर्ष की यात्रा का स्मरण कर रहे हैं। माननीय श्री बंकिम चंद्र चट्टोपाध्याय जी ने रचित वंदे मातरम की प्रत्येक पंक्ति में भारत की प्रकृति, मातृत्व, वात्सल्य, सौंदर्य और शक्ति का अद्भुत संगम है। गीत ने लाखों भारतीयों को अपने भीतर स्वतंत्रता का स्वप्न देखने का साहस दिया। असंख्य स्वतंत्रता सेनानी फांसी के तख्ते पर चढ़ते हुए और गोलियों का सामना करते हुए, यातनाओं को सहते हुए अपने अंतिम क्षणों में भी वंदे मातरम का उद्घोष करते रहे। राज्यसभायाः प्रश्नकालावसरे आवासन नगर विकास मंत्री मनोहर लालः विगत प्रशासनं गंभीरारोपैः आक्षिप्तवान्। असौ उक्तवान् यत् द्विसहस्रतमाब्दात् पूर्वं ग्रामीणक्षेत्रेषु इन्दिरावासयोजनायाः अन्तर्गतं बृहत् संख्यायां भवनानि निर्मितानि, किन्तु तेषु कानिचित् अर्धानि निर्माप्य एव त्यक्तानि, तेषां च आवण्टनपात्रं नागरिकेभ्यो न कृतम्। असौ उक्तवान् यत् एतेषाम् अर्धानाम् अपूर्णानाम् आवण्टनरहितानां गृहाणां कारणात् प्रशासनस्य कोषस्य अनेककोटीनां रूप्यकाणां हानिः भवति। सः उक्तवान् यत् तत्कालीनेन प्रशासनेन एतत् प्रकरणे उचितं प्रत्युत्तरं दातव्यम्। प्रशासनेन प्रतिपादितं यत् असौ देशस्य पृथक् पृथक् राज्येषु तीर्थस्थलेषु पर्यटन संवर्धनम् उद्दिश्य प्रसाद योजना नवरीत्या सज्जीकरोति। संस्कृतिमन्त्री गजेन्द्र सिंह शेखावतः गतदिने प्रश्नकालावधौ उक्तवान् यत् तीर्थयात्रा पुनरुद्धाराध्यात्मिक संवर्धन प्रसाद योजना 10 वर्षपूर्वं भारते तीर्थस्थलानां विकासाय, तेषां पुनरुद्धाराय च समारब्धा आसीत्। भारत निर्वाचनायोगेन पश्चिम बंगाले मतदातृसूच्यां संशोधनाय विशेष रोल इत्याख्यायाः पर्यवेक्षकाः नियुक्ताः। आयोगेन राज्यस्तरे सकलानां प्रक्रियाणां निरीक्षणार्थं वरिष्ठाधिकारी सुब्रत गुप्तः विशेष पर्यवेक्षकरूपेण नियुक्तः अस्ति। एते अधिकारिणः सुब्रत गुप्तस्य निर्देशने कार्यं करिष्यन्ति। एतेषां पर्यवेक्षकाणां मुख्यं कार्यं निर्वाचननामावल्यां त्रुटेः संशोधनं, तत्र पारदर्शितानयनं च भविष्यति।
चीन जापान देशयोः मध्ये संघर्षः पुनः एकवारं चरमस्तरे अस्ति। जापान देशस्य रक्षामन्त्री शिंजिरो कोइजुमी इत्येषः चीनी सेनाम् आलक्ष्य गम्भीरारोपं प्रकाशयन् उक्तवान् यत् तत्रत्या सेना अस्माकं विमानानि रडार इति निरीक्षणयन्त्रेण पिदधाति। एतस्याः घटनायाः अनन्तरं टोकियो स्थलेन कठोरपदक्षेपः गृहीतः अथ चीन देशं प्रति स्वीयः विरोधः प्रदर्शितः, यद्यपि चीन देशेन एते आरोपाः निराकृताः सन्ति। जापान देशस्य उत्तरपूर्ववर्ती क्षेत्रे 7.6 तीव्रतायुतः भूकम्पः समायातः, येन कारणेन तत्र झञ्झावातस्य सञ्चेतना प्रकाशितं गता अस्ति। काशी तमिल संगमम इत्येतस्य चतुर्थ समूहस्य सोमवासरे काशी विश्वनाथ धाम्नि पारंपरिकं भव्यं च स्वागतं सम्पन्नम्। काशी विश्वनाथ मन्दिरस्य शास्त्रिभिः अतिथीनाम् अभिनन्दनं पुष्पवर्षाभिः डमरुवादनैः वेदमन्त्रध्वनिभिश्च कृतम्। एतत्काले तमिलनाडुतः आगताः अतिथयः हर हर महादेव वणक्कम काशी इत्येवं जयघोषैः श्री विश्वेश्वरचरणेषु स्वां श्रद्धाम् अर्पितवन्तः। स्वागतस्य पश्चात् अतिथयः काशी विश्वनाथ कॉरिडोर इत्येतस्य भ्रमणं कुर्वन्तः धाम्नः ऐतिहासिकतां, स्थापत्यं, नवीनसुविधाः च ज्ञातवन्तः। डीडी न्यूज़ वाहिन्या भारतीय परंपरासु मूल्येषु चाधृतस्य विशिष्टकार्यक्रमस्य सुप्रभातम् इत्येतस्य प्रसारणं प्रतिसप्ताहं सोमवासरात् शुक्रवासरं यावत् प्रातः 7 वादने भवति। विगतेभ्यः द्विवर्षेभ्यः प्रसार्यमाणस्य अस्य कार्यक्रमस्य प्रशंसां स्वयं प्रधानमन्त्री नरेन्द्र मोदी अपि विहितवान्। असौ सामाजिके सञ्चारपटले एक्स इत्यत्र सन्देशं विलिख्य सुप्रभातम् इति एतस्य कार्यक्रमस्य महत्वाधाय भागं सुभाषितं प्रति विशेषरूपेण सर्वेषां ध्यानं तत्र आकृष्टवान् अस्ति। क्रिकेट वार्तायां क्रिकेट क्रीडा प्रतियोगितायाः निकष श्रृंखलायाः एकदिवसीय श्रृंखलायाः पश्चात् इदानीं भारत दक्षिणाफ्रीका दलयोः मध्ये पञ्चस्पर्धात्मिकायाः 20-20 श्रृंखलायाः क्रमः वर्तते। इयं श्रृंखला आगामि वर्षे भाव्यमानस्य 20-20 विश्वचषकस्य सन्दर्भेण उभयोः दलयोः कृते महत्वाधायिनी वर्तते। एतस्मिन् क्रमे अस्याः श्रृंखलायाः प्रथमा स्पर्धा अद्य सायं कटकस्थलस्य बाराबती क्रीडाङ्गणे क्रीडिता स्यात्। एतेन सहैव वार्तासंस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।